इन्द्रो देवष्टा असमा अवन्तु देवाः। ध्याये नित्यं महेशं रयतगिरिनभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरां वेदहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्यं वसानं विषवाद्यं विश्ववन्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ गुरवे नमः। प्रातः पूजनार्थे गन्धाक्षरपुष्पैः सम्पूज्य अतद्धूपः वनस्पते रसोद्धूतो गन्धाद्यो गन्धमुत्तमः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपं समर्पयामि। साज्यं च वरद संयुक्तं बन्धिना योजितं मया दीपं गृहाण देवेश त्रैलोक्योतिनिरावः। दीपं समर्पयामि। धूपदीपान्तरेण उपहारनैवेद्यं निवेदयामि। चतुरस्रमण्डलं कृतवादुपरि नैवेद्यपात्रं निधाय गायत्री मन्त्रेण पात्रान् प्रोक्षयेत्। धेनवाः अमृते कृत्यो सच्चन्द्रवरदेन परिषिञ्चामि। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करुणवरदनार्थे चन्दनं समर्पयामि। तथा च मङ्गलनीराञ्जनदीपं दर्शयामि। शिर्डी माझे पंढरपूर साई बाबा रे मावर बाबा रे मावर साई बाबा रे मावर शुद्ध भक्ते चंद्रभागा भाव पुंडलिक जागा पुंडलिक जागा भाव पुंडलिक जागा याहो याहो अवघे जन करू बाबांचे वंदन साईंचे वंदन करू बाबांचे वंदन म्हणून बाबा साये जाव पाव माझे आये पाव माझे आये धाव पाव माझे आये। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। ओम सुमुखैश्च कदन्तश्च कपिलो गजकर्णकलम्बोदरश्च विकटविघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षो फालचन्द्रो गजाननः वक्रतुण्डा शूर्पकर्ण हेरम्बा स्कन्दपूर्वजा षोडशैतानि नामानि आपणे शृणुयादपि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्रीमहालक्ष्मीगणाधिपतिदेवताभ्यो नमः। ओम नमः शिवाय। ओम नमः शिवाय। ओम नमः शिवाय। ओम नमः श्रीमहागणाधिपति श्रीमातृ महादेव महालक्ष्मी श्री महाविष्णु ब्रह्म विष्णु महेश स्वरूप श्री दत्तात्रेय नमः। श्री दत्ता शरण मम। श्री पांडुरंगाय नमः। श्री पांडुरंगाय शरण मम। ओम नमो नारायणाय नमो भगवते वासुदेवाय नमो गोविंदाय नमः अनंत पद्मनाभेश्वराय नमः अच्युताय नमः पद्मनाभाय माधवस्वरूप नमः। श्री विश्वावसनाम संवत्सरे उत्तरायणे वसंत ऋतौ वैशाखमासे बहुलपक्षे शुभवासरे इंदुवासरे सोमवासरे महादेवार शिववार शुभवार शुभ नक्षत्र शुभतिथौ प्रातःकालः समर्थ सद्गुरु श्री शिरडी साईनाथ महाराज की जय। ओम श्री गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। श्री गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री साईनाथ गुरुवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्री मेधदक्षिणामूर्तये नमो नमः। सद्गुरु साईनाथ देवताभ्यो नमो नमः शिवाय। ओम नमस्ते अस्तु भगवान् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिव श्रीमन्महादेवाय नमो नमः। ओम सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। ओम सोमवती अमावस्या चंद्र भगवान की जय। अमावस्या पर्वते नमः। श्री कालभैरव भगवान की जय। साई बाबा की जय।